यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे स्त्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मणिषाणाम् अमुं मणिषाणां सर्वं मणिषाणां तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ओम शांति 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 ओम जातवेदसे सुनवाम सोममरातीयतो दहाति वेदः सनः परुषदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयालभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथिवीं बहुलानमुर्वीं